इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधिः तिवारी। आदौ मुख्यवार्ताः। उत्तरप्रदेशस्य मुख्यमन्त्रिणा योगी आदित्यनाथेन ऐषमो महाकुम्भाय समर्पिता आकाशवाण्याः कुम्भवाणी वाहिनी शुभारम्भिता। राष्ट्रपति पदासीना द्रौपदी मुर्मु अवोचत् यत् भारतीय प्रवासिनः वैश्विक समुदायस्य समक्षे भारतस्य यथार्थचित्रं प्रदर्शयन्ति। राष्ट्रपतिः प्रवासी भारतीय दिवस सम्मेलनस्य समापन समारोहे भाषमाणा आसीत्। विदेशमन्त्री डॉ एस जयशंकरः उक्तवान् यत् लिंगाधारित समानता अथ च महिला विकासः भारतस्य वैदेशिक नीति अन्ताराष्ट्रिय सम्बन्धानाम् अभिन्नाङ्गत्वेन अभिज्ञायेते इति। दिल्ली विधानसभा निर्वाचनाय अधिसूचना निस्सारिता। अपि च इण्डियन सुपर लीग फुटबॉल इत्येतस्यां प्रतिस्पर्धायाम् अद्य सायंकाले गुवाहाट्यां नॉर्थ ईस्ट यूनाइटेड दलस्य सामुख्यं पंजाब एफसी दलेन सह भविष्यति। अथ वार्ताः विस्तरेण। उत्तरप्रदेशस्य मुख्यमन्त्री श्री योगी आदित्यनाथः ऐषमो महाकुम्भाय समर्पितायाः आकाशवाण्याः कुम्भवाणी वाहिन्याः शुभारम्भं विहितवान्। अस्मिन्नवसरे भाषमाणः मुख्यमन्त्री विश्वासं प्रकटितवान् यत् कुम्भवाणी न केवलं लोकप्रियतायाः नवीनतां शीर्षतां प्राप्स्यति अपितु महाकुम्भस्य भावं सुदूरवर्तीषु ग्रामेषु निवसतां जनानां मध्ये प्रापयिष्यति ये हि भौतिकरूपेण अस्य ऐतिहासिक महोत्सवे भागं न ग्रहीतुम् अशक्नुवन्। लोक परंपरा और लोक संस्कृति को आम जन तक पहुंचाने के लिए हमारे पास जो सबसे पहले कोई एक माध्यम था आकाशवाणी का। दूर दराज के क्षेत्रों में जहाँ पे कनेक्टिविटी के इश्यू होते हैं वहाँ पर बहुत सारी ऐसी चैलेंजेस थे। उन चैलेंजेस को भी ध्यान में रखते हुए प्रसार भारती के एफएम चैनल ने कुंभवाणी के नाम पर इस विशेष एफएम चैनल को यहाँ पे शुभारंभ करने की कार्रवाई प्रारंभ की है। मैं इसके लिए उत्तर प्रदेश सरकार की ओर से प्रसार भारती को हृदय से धन्यवाद देता। तेन सबलं प्रतिपादितं यत् एषा वाहिनी कुम्भसम्बद्धाः सूचनाः विविधसमुदायान् प्रति प्रापयिष्यति। अत्रावसरे मुख्यमन्त्रिणा प्रोदीरितं यत् महाकुम्भः एषः ऐक्यभावनायाः सन्देशं प्रसारयतीति। जो महाकुंभ है ये केवल एक आयोजन नहीं है बल्कि गौरव और गर्व का एक महासमागम है। यहाँ न पंथ का भेद है न जाति का भेद है। सभी पंथ और संप्रदाय एक साथ आस्था की डुबकी लगा करके प्रयागराज के माध्यम से सनातन गर्व के प्रति इस संदेश को पूरे देश और पूरी दुनिया तक लेके जाते हैं। मुख्यमन्त्रिणा उक्तं यत् आकाशवाणी एव जनैः सह भारतीय संस्कृतेः योजकत्वेनापि अस्ति। स्वबाल्यं संस्मरन् श्री योगी उक्तवान् यत् बाल्यकाले सोऽपि रामचरितमानसम् आकाशवाणी माध्यमेन शृणोति स्म। श्री योगिना उक्तं यत् प्रसारभारत्याः सुन्दररीत्या कुम्भवाणी माध्यमेन महाकुम्भस्य भावं गृहीतमस्ति। अस्मिन्नवसरे कुम्भमङ्गलध्वनिरपि लोकार्पितः। अत्रावधौ सूचना प्रसारण राज्यमन्त्री डॉ एल मुरुगनः कार्यक्रमे एतस्मिन् दृश्य श्रव्य माध्यमेन सहभागितां कृतवान् तथा च मुख्यमन्त्रिणः वाहिनी लोकार्पणाय आभारं प्रकटितवान्। प्रसारभारत्याः अध्यक्षः नवनीतकुमार सहगलः उक्तवान् यत् प्रसारभारत्याः आकाशवाण्याः दूरदर्शनस्य च माध्यमेन महाकुम्भस्य प्रसारणाय महान्तः प्रबन्धाः कृताः सन्ति। राष्ट्रपति पदासीना द्रौपदी मुर्मु अवोचत् यत् भारतीय प्रवासिनः जनाः सर्वेषु क्षेत्रेषु यथा औषध प्रविधि प्रभृतिषु उत्तमं प्रदर्शनं कुर्वन्तः सन्ति। राष्ट्रपतिः प्रवासी भारतीय दिवस सम्मेलनस्य समापन समारोहे भाषमाणा आसीत्। अयं कार्यक्रमः भुवनेश्वरस्य जनता मैदान इत्यस्मिन् स्थाने समायोजितः। अस्मिन्नवसरे राष्ट्रपतिः भारतीय प्रवासिभ्यः विविधक्षेत्रेषु उत्कृष्टतायै प्रवासी भारतीय सम्मानमपि प्रदत्तवती।
केन्द्रीय मन्त्रिणः डॉक्टर एस जयशंकरः, जुवेल ओरावः, धर्मेन्द्र प्रधानः तथा च ओडिशायाः राज्यपालः श्री हरिबाबू कंभमपतिः, ओडिशायाः मुख्यमन्त्री मोहन चरण मांझी अन्ये च विशेष गणमान्याः समुपस्थिताः आसन्। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि समुपलब्धो भविष्यति। विदेशमन्त्री डॉ सुब्रह्मण्यम जयशंकरः प्रत्यपादयत् यत् यावत्पर्यन्तं मानवजीवनस्य आधारगतावश्यकतानां पूर्तिः नैव भवति तावत्पर्यन्तं पूर्णविकासस्य लक्ष्यम् असाध्यं भविष्यतीति। श्री जयशंकरः उक्तवान् यत् लिङ्गाधारित समानता अथ च महिलाविकासः भारतस्य विदेशनीतेः अन्ताराष्ट्रिय सम्बन्धानां च अभिन्नाङ्गत्वेन अभिज्ञायेते इति। भुवनेश्वरे अद्य प्रवासी भारतीय दिवसस्य चतुर्थसत्रस्य अध्यक्षपदम् अलङ्कुर्वता श्री जयशंकरेण एतत् प्रोदीरितम्। अत्रावसरे असौ प्रवासी दिवसः, महिला नेतृत्वं, प्रभावोत्सवं च नारीशक्तिः इत्येतस्मिन् विषये चर्चां कुर्वन् महिला सम्बद्धेषु विविधेषु विषयेषु स्वीयविचारान् प्रकटितवान्। अवधेयास्पदं वर्तते यत् अद्य 18 प्रवासी भारतीय दिवस सम्मेलनस्य अन्तिमः दिवसो विद्यते। प्रधानमन्त्री श्रीमोदी उक्तवान् यत् सः 2047 ख्रीस्ताब्दं यावत् विकसितं भारतं निर्मातुं याः अपि समस्याः सन्ति तासां समेषां समाधानानि वाञ्छति। असौ सबलं प्रतिपादितवान् यत् सर्वकारीय योजनानां 100% जनप्रापणं भवेदिति। अयमेव वास्तविकः सामाजिक न्यायः, धर्मनिरपेक्षता च वर्तेते। भारतस्य अग्रिमोद्यमिना निखिल कामथेन समम् एकस्मिन् साक्षात्कारे प्रधानमन्त्रिणा उक्तं यत् मनुष्यत्वेन तस्माद् अपि च्युतयः सम्भवाः, परन्तु ताः कदापि दुर्भावयुताः न भवितुं शक्नुवन्ति। प्रधानमन्त्रिणा प्रोक्तं यत् राजनीत्यां साफल्यार्थं समर्पण, दृढनिश्चय, उत्तमदलसदस्य सर्वदोपलब्धादयः गुणाः परमावश्यकाः सन्ति। मेरा हौसला ज्यादा बुलंद हो चुका, मेरे सपनों का विस्तार हो चुका है, मेरे अरमान बढ़ते चले जा रहे हैं। कहने का तात्पर्य है कि मुझे 2047 विकसित भारत मतलब की भाषण नहीं है जी। टॉयलेट 100% हो जाना चाहिए, बिजली 100% होनी चाहिए, नल से जल 100% हो जाना चाहिए, सामान्य मानवी को 100% डिलीवरी होनी चाहिए। दिल्ली विधानसभा निर्वाचनाय अधिसूचना अद्य प्रसारिता। अनया अधिसूचनया सह 70 सदस्यात्मकेभ्यः विधानसभासनेभ्यः नामाङ्कन प्रक्रिया समारब्धा। प्रत्याशिनः जनवरी मासस्य 17 दिनाङ्कं यावत् नामाङ्कनपत्राणि पूरयितुं शक्नुवन्ति। तत्रैव नामाङ्कन प्रत्यावर्तनस्य अन्तिमं दिनं जनवरी मासस्य 20 दिनाङ्को वर्तते। अवधेयास्पदं वर्तते यत् मतदानं फरवरी मासे 5 दिनाङ्के, अपरत्र मतगणना 8 दिनाङ्के समुद्घोषितं वर्तते। छत्तीसगढ़ राज्ये बीजापुर जनपदे 13 संख्यकैः माओवादिभिः आत्मसमर्पणं कृतम्। जनपदस्य वरिष्ठाधिकारिणां केन्द्रीयारक्षितारक्षिबलानां समक्षे एतैः माओवादिभिः आत्मसमर्पणं कृतम्। एतेभ्यः माओवादिभ्यः आहत्य 13 लक्षरूप्यकाणां धनराशिः समुद्घोषितः। एतेषु 2 माओवादिन्योः 5 लक्षरूप्यकाणि, अपरत्र 3 माओवादीषु 1 लक्षरूप्यकाणि उद्घोषितानि सन्ति। आरक्षकाधीक्षकेन सूचितं यत् शरणागतेभ्यः माओवादिभ्यः छत्तीसगढ़ प्रशासनस्य पुनर्वास नीत्याः अन्तर्गतं 25,000 रूप्यकाणां राशिः प्रदत्तः। श्रीलंकादेशे अद्य कोलम्बो नगरे आयोजिते प्रथमे भारत श्रीलंका हिन्दी सम्मेलने हिन्दीभाषायाः प्रथमः प्रमाणपत्र पाठ्यक्रमः समारब्धः। अस्य पाठ्यक्रमस्य अनावरणं श्रीलंकादेशस्य उच्चशिक्षामन्त्रालयस्य उपमन्त्री डॉ मधुरा सेनेव्रैरत्न इत्येषः श्रीलंकादेशेन च भारतस्य उच्चायुक्तः संतोष झाः कृतवन्तौ। इण्डियन सुपर लीग फुटबॉल इत्येतस्यां प्रतिस्पर्धायाम् अद्य प्रतिस्पर्धा भविष्यति। इति वार्ताः।